ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अच्सन्धिप्रकरणे भवामः। अच्सन्धौ अपि प्रकृतिभावः अस्माभिः पठ्यमानः वर्तते। अस्य प्रकरणस्य एकषष्टितमः पाठः गतपाठः सम्पन्नः। अस्मिन् पाठे वयं तत्र ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मिन् सूत्रे महाभारतश्लोके मणीवोष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इति श्लोके मणिवा इत्येवं पदविभागं कृत्वा तत्र साधुत्वसमन्वयनं कृतवन्तः। तत्र मणि इव एवं रीत्या प्रयोगस्तु नास्ति, अन्यथा तत्र प्रगृह्यसंज्ञा स्यात्। ईदूदे द्विवचनं प्रगृह्यं ततः प्रकृतिभावः अपि स्यात्, तेन सवर्णदीर्घः न स्यात्। परन्तु अत्र मणि इव इति पदच्छेदः एव नास्ति। अत्र तु मणि वा इति वा पदच्छेदः वर्तते। अत्र व अथवा वा इति अव्ययम् इवार्थे प्रयुक्तं वर्तते। तेन नास्ति दोषः कवेः अस्मिन् प्रयोगे इति अस्माभिः काचित् विशिष्टा युक्तिः, विशिष्टश्च कश्चन विचारः तत्र ग्रन्थकारेण कृतः दृष्टः। अग्रे ततः परम् अस्माभिः प्रकृतिभावप्रकरणस्य अथवा प्रगृह्यसंज्ञाविधानस्य सूत्रान्तरम् आरब्धं। तच्च सूत्रम् अदसोमात् इति भवति। तत्र तस्य अर्थः दृष्टः। अस्मात् परौ नाम अदसशब्दस्य यानि रूपाणि भवन्ति तेषु मकारः यत्र यत्र दृश्यते तस्मात् मकारात् परस्य परौ यौ ईदूतौ अर्थात् ईकारः अथवा ऊकारः भवति, तस्य प्रगृह्यसंज्ञा भवति इति। तेन अस्माभिः तत्र अमी ईशा इति एकम् उदाहरणं दृष्टम्। अदसशब्दस्य सर्वाणि अपि रूपाणि तत्र पठितानि, ज्ञातानि। तेषु क्व मकारात् परतः ईकारः अथवा ऊकारः भवति इत्यपि अस्माकं परिचयः अस्ति। किञ्च युक्तिपूर्वकम् अस्माभिः गतसूत्रात् ईदूदेत् इति पदात् ईदूत् केवलम् एतावानेव भागः अनुवर्तते, न तु एत् इत्यपि अनुवर्तते। ततः परं द्विवचनम् इत्यस्यापि अत्र अनुवर्तनं न भवति। कुतः? यतः अदसशब्दे मकारात् परतः ऊकारः ईकारश्च बहुवचनेषु अपि दृश्यते। अतः एतद्युक्तिद्वयमपि अस्माभिः तत्र दृढतया ज्ञातम्। ततः परम् अमी ईशा इत्यस्मिन् उदाहरणे अमी इत्यत्र कथं मूलतः अदसशब्दः भवति, कथञ्च तत्र मकारः लभ्यते, कथञ्च तत्र मकारात् परतः ईकारः लभ्यते इति तत्र शब्दाधिकारस्था प्रक्रिया अत्र व्याख्यात्रा यथा लाघवेन अथवा सरलतया बोधिता तद्वद् अस्माभिः सा प्रक्रिया अपि दृष्टा। अमी इत्यस्य रूपस्यापि निर्माणं कृतं। ततः अमी ईशाः इति रूपमपि साधितं। तत्र प्रगृह्यसंज्ञाकारणात् प्रकृतिभावसिद्धिः अपि अस्माभिः कृता। समीचीनम्। एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। सम्यक्। इदानीं वयम् अग्रिमं
पाठम् आरभामहे। ततः पूर्वं गतपाठस्य अन्ते व्याख्यायाः का पङ्क्तिः अस्माभिः पठिता ताम् एकवारं वदामि। सा पङ्क्तिः गतपाठस्य अन्तिमा पङ्क्तिः एवमासीत्। अत्र ईकारस्य द्विवचनत्वाभावात् पूर्वसूत्रेण प्रगृह्यसंज्ञा न प्राप्ता इत्यनेन सा विधीयते इति अस्माभिः तत्र पठितं। तदधुना नाम एतावान् विशेषः, एतावान् तत्र विषयः गते पाठे 61तमे पाठे प्रवृत्तः। तदधुना अत्सन्धिप्रकरणस्यास्य 62तमः पाठः आरब्धः भवति, अथवा 62तमः पाठः आरब्धः भवति, अथवा 62 पाठः आरब्धः भवति, अथवा 62 पाठः आरब्धः भवति। पश्यन्तु तर्हि 4 रूपाणि मया उक्तानि। 62 इति एतस्य कृते वक्तुं कथं 4 रूपाणि भवन्ति तत्सर्वमपि तद्धितप्रकरणे स्फुटीभविष्यति। भवतु, प्रकृतम् अनुसरामः। मित्राणि, एकम् उदाहरणं तु अस्माभिः साधितम्। इदानीं मूले तत्र द्वितीयम् उदाहरणं दत्तम् अस्ति। अपि च अवधानम् एकं कर्तव्यम्। अस्माभिः प्रथमम् उदाहरणं साधितं खलु, तत् पुल्लिङ्गे एव अस्ति। अमि इति रूपम् अदशब्दस्य पुल्लिङ्गे प्रथमाविभक्तेः बहुवचनान्तं भवति। तत्र सिद्ध्या नाम रूपसिद्ध्या अथवा शास्त्रीयप्रक्रियया अपि तत् ज्ञातुं शक्यते। सरलतया तत्र ईशाः इति विशेषणं दत्तं वर्तते, तच्च पुल्लिङ्गस्य विशेषणं वर्तते। अतः तत्र ईशाः इति पुल्लिङ्गस्थस्य विशेषणत्वात् अमि इत्यपि पुल्लिङ्गे एव इत्यपि अस्माभिः चिन्तनीयम्। आम्, ईशशब्दात् टापि सति स्त्रियामपि ईशाः इत्येव भवितुम् अर्हति इति यदि केनापि उच्यते, तर्हि अमि इति तु सर्वथा पुल्लिङ्गे एव भवति। स्त्रीलिङ्गे तु अमि इति रूपं कदापि न भवति। अतः सर्वनामविशेषणम् अमि इति रूपं वा दृष्ट्वा वयम् अत्र दृढं निर्णेतुं शक्नुमः यत् इदम् उदाहरणं पुल्लिङ्गे एव अस्ति। सम्यक्। किमर्थं स्त्रीलिङ्गस्य उदाहरणं न स्वीकृतम्? अथवा अग्रिमम् उदाहरणमपि पुल्लिङ्गे एव कुतः? स्त्रीलिङ्गस्य अथवा नपुंसकलिङ्गस्य उदाहरणम् अत्र कुतः न स्वीक्रियेत? तत्सर्वम् अनुपदमेव व्याख्यायाम् अग्रे स्फुटीभविष्यति। समीचीनम्। अस्तु, अग्रिमम् उदाहरणं पश्यामः। अग्रिमम् उदाहरणमस्ति रामकृष्णावमू आसाते। पश्यन्तु, अत्रापि पुल्लिङ्गस्य एव इदम् उदाहरणम् इति वक्तुम् अमू इत्यस्य विशेषेण विशेष्यपदम् उपात्तम्, अर्थात् पठितम् अथवा गृहीतं। किं? रामकृष्णौ। अमू आसाते इति तु नोक्तवान्। ज्ञायते वा न वा? अमू आसाते इत्येव नोक्तवान्। यदि तावदेव यदि कथयति स्म तर्हि अमू इति प्रयोगः स्त्रीलिङ्गे अपि भवति खलु। अतः तत्र स्त्रीलिङ्गस्य द्विवचने यद्रूपं भवति, प्रथमाविभक्तेः द्विवचने, द्वितीयाविभक्तेः च द्विवचने, तस्य कदाचित् ग्रहणम् अत्र स्यात्। अथवा पठितारः अध्येतारः अत्र एवं चिन्तयेयुः यत् प्रकृते अमू इति स्त्रीलिङ्गस्यापि स्वीकर्तुं शक्यते रूपं, परन्तु तथा न भवति। कुतः? यतः स्त्रीलिङ्गस्य अत्र उदाहरणं न भवत्येव। कुतः न भवति तत्तु अग्रे ज्ञास्यते। भवतु
तर्हि वयम् इदानीम् अग्रिमं यद् उदाहरणं पठन्तः स्मः तदपि पुल्लिङ्गे एव अस्ति अमू इति। पुल्लिङ्गस्फोरणाय तत्र विशिष्टं विशेष्यपदं यत् पुल्लिङ्गे एव सम्भवति तादृशं पठितं रामकृष्णौ इति। आसाते इति तु आस् उपवेशने इति धातोः तत्र क्रियापदं भवति। आस्ते, आसाते, आसते एवं रीत्या तस्य रूपाणि भवन्ति। तेषां च रूपाणां स्पष्टीकरणम् अस्माभिः तत्र शब्दाधिकारप्रकरणे करिष्यते। समीचीनं भवतु। तर्हि तत्र इदानीं रूपसिद्धिं कुर्मः, व्याख्यातारम् अनुसरामः। किं कथयति? पुल्लिङ्गात् अधशब्दात् विशेषेण कथयन्नस्ति, अत्र व्यवधानं कर्तव्यं। पुल्लिङ्गात् इति पुल्लिङ्गात् अधशब्दात् प्रथमाद्विवचने औङि कः प्रत्ययः भवति? औ इति प्रत्ययः। औङ् इति औ इत्यस्य नामान्तरं भवति। अतः का स्थितिः जायते? अदस् अदस् औ इति। समीचीनं। ततः कथयति त्यदाद्यत्वम् अर्थात् त्यदादिनामः इत्यनेन सूत्रेण अदस् इत्यत्र यः सकारः तस्य सकारस्य स्थाने अत्वं भवति, अकारः भवति। अतः अद औ इति पररूपत्वम् अर्थात् तत्र अतो गुण इत्यनेन पररूपं भवति। कयोः स्थाने? द्वयोः अकारयोः स्थाने। एतौ द्वौ अकारौ कौ दकारात् परतः विद्यमानः अ अपि च सकारस्य स्थाने आगतः यः अ, तयोः स्थाने परस्य रूपं भवति। अतः अद इत्येव आयाति। सम्यक्। तर्हि का स्थितिः जाता? अद औ। तदनन्तरं कथयति वृद्धिरेचि। तत्र अवर्णात् एचि परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति इति सूत्रम् अस्माभिः पूर्वं पठितमेव। अतः अद औ इत्यत्र वृद्धिः भवति। अकार औकारयोः स्थाने औ इति एकादेशः भवति। अतः अदौ इति जायते। कथयति अदौ इति स्थिते। ततः कथयति अदसोसेर्दादुदोमः इति कथयति औकारस्य उत्वं नाम औ यः वर्तते तस्य स्थाने ऊत्वं न ऊत्वं भवति। नाम दीर्घः ऊकारः आगत्य तिष्ठति। अतः किं भवति? अदू इति। औकारस्य ऊकारः जातः खलु, तर्हि किं जातम्? अदू इति। ततः कथयति दकारस्य मत्वम् अर्थात् अदसोसेर्दादुदोमः इत्यनेन एव सूत्रेण तत्र विद्यमानः यः दकारः तस्य दकारस्य मत्वं मकारः तेनैव सूत्रेण दकारस्य मकारः अपि क्रियते। तर्हि का स्थितिः जाता अधुना? अमू इति रूपं। सम्यक्। तर्हि वयं पश्यन्तः एव स्मः। अमू इदानीं मूले उदाहरणं प्रति गच्छन्तु। अमू आसाते। सम्यक्। अमू आसाते इत्यवस्थायां तत्र अमू इत्यस्य तु अदसो मात् इत्यनेन विद्यमानस्य तत्र ऊकारस्य नाम अमू इत्यस्मिन् विद्यमानस्य ऊकारस्य प्रगृह्यसंज्ञा भवति। प्रगृह्यसंज्ञा जाता इति कृत्वा ततः परतः अच् तु अस्ति एव। अतः पूर्वपरयोः अतः तत्र यणकार्यं न भवति, अपि तु प्लुतप्रगृह्याः अचिनित्यम् इत्यनेन नित्यतया एव तत्र प्रकृतिभावः भवति। अतः अम्वासाते इति अनिष्टः प्रयोगः यणसन्धियुक्तः। अतः अमू आसाते इत्येव तत्र व्यवहर्तव्यं। सम्यक्। समीचीनं। ततः अग्रे कथयति। इदानीम् अग्रे केचन विचाराः अत्र क्रियमाणाः सन्ति। किं कथयति?
यद्यपि अयम् ऊकारः द्विवचनं भवति, सम्यक्, तथापि पूर्वसूत्रेण प्रगृह्यत्वे कर्तव्ये उत्वमत्वयोः असिद्धतया। इदानीम् अत्र कश्चन विशिष्टः विचारः अस्ति। आदौ यद्यपि इत्यतः पङ्क्तेः समन्वयनादपि पूर्वम् अत्र कथयामि भवतां कृते। द्विवचने खलु एषः ऊकारः लब्धः, तर्हि ईदूदे द्विवचनं प्रगृह्यम् इत्यनेन सूत्रेण एव तत्र अस्य ऊकारान्तस्य द्विवचनस्थस्य प्रगृह्यसंज्ञा कुतो नोच्येत? तेन एव सूत्रेण अत्र प्रगृह्यसंज्ञा वक्तुं शक्या खलु, एवं खलु? तथापि ईदूदे द्विवचनं प्रगृह्यम् इत्यस्य सूत्रस्य कृते यद्यदपेक्षितं तत्तत् सर्वम् अमू आसाते इत्यत्र अस्ति। तथापि तेन सूत्रेण अत्र प्रगृह्यसंज्ञा न उच्यते, परन्तु अदसोमात् इत्यनेन एव प्रगृह्यसंज्ञा उच्यते। कुतः तत् अस्माभिः अवगन्तव्यम् अस्ति इदानीं। तदर्थं किञ्चित् असिद्धवत्वप्रतिपादकसूत्रमपि स्मरन्तु। पूर्वत्रासिद्धं, सम्यक् भवतु। इदानीम् एतां पङ्क्तिं पठामः। किं कथयति? यद्यपि अयम् ऊकारः द्विवचनं भवति। कः ऊकारः? अधुनैव अस्माभिः यद्रूपं साधितम् अमू इति। अमू इत्यस्मिन् रूपे विद्यमानः यः ऊकारः सः द्विवचनं भवति। कथयति? तथापि पूर्वसूत्रेण तस्य प्रगृह्यत्वं न प्राप्तं। नाम पूर्वसूत्रेण तस्य प्रगृह्यत्वं क्षन्तव्यः। किम् उक्तवान्? अहम् अग्रिमपङ्क्तौ गतवान्, पुनः गच्छामि। पुनः पठामि। यद्यपि अयम् ऊकारः द्विवचनं भवति, तथापि पूर्वसूत्रेण प्रगृह्यत्वे कर्तव्ये। नाम पूर्वसूत्रेण एव यदि अत्र प्रगृह्यत्वं कर्तव्यं, तर्हि कथयति? उत्वमत्वयोः असिद्धतया। नाम तत्र ईदूदे द्विवचनं प्रगृह्यम् इति का अस्ति इति चेत् सपादसप्ताध्यायी अस्ति। समीचीनम्। उत्वमत्वम् अस्माभिः केन सूत्रेण कृतम् इति चेत् अदसोसेर्दादुदोमः। क्व कृतं? तदर्थं भवन्तः अमू इत्यस्य प्रक्रियां लिखितवन्तः एव सन्ति पुरतः इति अहं भावयामि। तेन भवताम् अस्याः पङ्क्तेः स्पष्टतायै समस्या एव न भविष्यति। सम्यक्। तर्हि पश्यन्तु, अदौ इत्यस्याम् अवस्थायां खलु अस्माभिः तत्र यदा वृद्धिरेचि एतदनन्तरं वृद्धेः विधानानन्तरम् अदौ इति रूपं यदा साधितं, तदा औकारस्य ऊकारादेशः, दकारस्य च मकारादेशः खलु कृतः अस्माभिः। अमू इति साधितं। तत् केन सूत्रेण कार्यद्वयं कृतं? किं कार्यद्वयम्? उत्वं मत्वं च, अर्थात् क्षन्तव्यः, ऊत्वं मत्वं च, अर्थात् अदौ इत्यत्र औकारस्य स्थाने ऊ इति आदेशः, अपि च तस्य दकारस्य स्थाने म इति आदेशः। म इति आदेशः तच्च केन सूत्रेण कृतम्? अदसोसेर्दादुदोमः। तच्च सूत्रं कुत्र भवति? त्रिपाद्यां भवति। भवतां पुरतः अष्टाध्यायी अपि अस्ति इति भावयामि। पश्यन्तु, अष्टमाध्यायं, तत्र अष्टमाध्यायस्य द्वितीयः पादः अस्ति। अशीतितमं सूत्रं तत्र भवति। किम्? अदसोसेर्दादुदोमः। सम्यक्। तर्हि ईदूदे द्विवचनं प्रगृह्यम् इति का इति चेत् सपादसप्ताध्यायी उत्वमत्वविधायकं सूत्रं तत्र अदसोसेर्दादुदोमः। तत्सूत्रं किम् इति चेत् त्रिपादी। अतः सपादसप्ताध्याय्याः दृष्टौ त्रिपादी असिद्धा भवति इति वयं पठितवन्तः स्मः। अतः ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रस्य दृष्टौ
व्याख्यागतपङ्क्तेः समन्वयनादपि पूर्वं मां शृण्वन्तु अवधानेन। ईदुदेद्विवचनं प्रगृह्यम् इति सूत्रस्य दृष्टौ तत्र उत्वमत्वविधायकं सूत्रम् अदसोसेर्दादुदोमः इति असिद्धं नास्ति एव। तर्हि ईदुदेद्विवचनं प्रगृह्यम् इति सूत्रस्य दृष्टौ अमू इति रूपमेव न भवति कदापि। कुतः? यतः ईदुदेद्विवचनम् इति सूत्रं तु अदसोसेर्दादुदोमः इति सूत्रं न जानाति एव। तस्य दृष्टौ तु तस्य सूत्रस्य अस्तित्वमेव नास्ति, असिद्धं तद्। यदि तत् सूत्रमेव असिद्धं तर्हि तेन सूत्रेण यत् कार्यं क्रियते ऊत्वं मत्वं च तद् उभयमपि तस्य दृष्टौ नास्ति। कस्य दृष्टौ? ईदुदेद्विवचनं प्रगृह्यम् इत्यस्य दृष्टौ। तर्हि तत् कार्यद्वयमेव यदि नास्ति, सः यदि मकारात् परतः च ऊकारमेव न पश्यति, सः तु दकारं पश्यति, दकारात् परतः च औ इति वर्णं पश्यति। तर्हि कथं वा ईदुदेद्विवचनं प्रगृह्यम् इति सूत्रं तत्र प्रगृह्यसंज्ञां कर्तुं शक्नुयात्? क्व अमु आसाते इत्यत्र समीचीनम्। अतः ईदुदेद्विवचनं प्रगृह्यम् इत्यनेन प्रगृह्यसंज्ञा अत्र भवितुं नार्हति असिद्धत्वात् इति विषयः अवगतः। ईदुदेद्विवचनं प्रगृह्यम् इत्यनेन तु तत्र प्रगृह्यसंज्ञा न भवितुम् अर्हति। कुतः? यतः तस्य दृष्टौ मकारोऽपि नास्ति, ऊकारोऽपि नास्ति, अमु इति रूपमेव नास्ति, अदौ इत्येव अस्ति। सम्यक्। अधुना इतोपि व्याख्यायाः पङ्क्तेः पठनात् पूर्वम् इतोपि मां शृण्वन्तु अवधानेन। सरलतया आदौ बोधयामि, ततः व्याख्याता किं कथयन् अस्ति तस्य अवगमनाय भवतां क्षणमपि नापेक्षितम्। इदानीं तत्र भवन्तः पृच्छेयुः, तर्हि केन प्रगृह्यसंज्ञा वक्तव्या? तर्हि मया उच्यते अदसोमात् इति यत् सूत्रं पठ्यमानं वर्तते तेन प्रगृह्यसंज्ञा वक्तव्या। तर्हि भवन्तः पुनः स्वकीयं पक्षम् उपस्थापयन्ति अत्र। किं भोः, भवन्तः मां पृच्छन्ति, किं भोः, यथा ईदुदेद्विवचनं प्रगृह्यम् इति सपादसप्ताध्यायी खलु, तद्वत् अदसोमात् इत्यपि सपादसप्ताध्यायी एव किल वर्तते। यतः साक्षात् ईदुदेद्विवचनं प्रगृह्यम् इति सूत्रसमनन्तरमेव अदसोमात् इति सूत्रं पठितं वर्तते। सम्यक्। तर्हि यथा ईदुदेद्विवचनम् इति सूत्रदृष्ट्या अथवा सूत्रदृष्टौ उत्वमत्वम् असिद्धम्, अर्थात् अदसोसेर्दादुदोमः इति सूत्रम् असिद्धं, तथा अदसोमात् इत्यस्य दृष्टौ अपि असिद्धमेव खलु। तर्हि कथं वा अदसोमात् इत्यनेन सूत्रेण अपि अत्र प्रगृह्यसंज्ञा वक्तुं शक्येत। यतः तन्मते अपि तत्सूत्रं त्रिपादिस्थत्वात् असिद्धमेव खलु। अतः ईदुदेद्विवचनं प्रगृह्यम् इति सपादसप्ताध्याय्याः सूत्रम् उत्वमत्वं द्रष्टुं न शक्नोति, अथवा तन्मते उत्वमत्वम् असिद्धं, तर्हि निश्चयेन अदसोमात् इत्यस्य सूत्रस्य दृष्टौ अपि उत्वमत्वे असिद्धे स्याताम्। उत्वमत्वविधानम् असिद्धं स्यात्। तेन अदसोमात् इत्यनेनापि सूत्रेण प्रगृह्यसंज्ञा अमू आसाते इत्यत्र न भवति। प्रगृह्यसंज्ञा यदि न भवति तर्हि अत्र प्रकृतिभावः अपि न भवति। अतः प्रकृतिभावः यदि न भवति तर्हि सन्धिकार्यम् अवश्यम् एव अत्र भवेत्।
समीचीनं। तथा चेत् अंवासाते, रामकृष्णौ अंवासाते, एवं रीत्या प्रयोगः भवेत् खलु इति भवन्तः मां पृच्छेयुः। इति चेत् इदानीं मया उच्यते यत् मित्राणि, भवद्भिः सम्यक् स्वकीयः पक्षः उपस्थापितः, उत्तमरीत्या तत्र सम्यक् शङ्कितं, भवतां शङ्का युज्यते अपि, तत्र नास्ति सन्देहावसरः। परन्तु इदानीम् अहं भवद्भिः श्रोतव्यः। पश्यन्तु, सत्यम् अङ्गीकुर्मः यत् अदसोमात् इत्यपि सपादसप्ताध्यायी, सम्यक्। परन्तु तथापि अदसोमात् इत्यस्य सूत्रस्य दृष्टौ अदसो सेर्दादुदोमः इति सूत्रम् असिद्धं न भवति। किं भोः, भवन्तः वदेयुः, किं भोः कथमेवम् इति चेत् सत्यम् एवमेव। तत् कथम् इति चेत् आरम्भसामर्थ्यात्। समीचीनं। यदि अदसोमात् इत्यस्य सूत्रस्य दृष्टौ उत्वमत्वविधानम् असिद्धं स्यात्, तर्हि सूत्रं व्यर्थमेव स्यात्, सूत्रस्य प्रयोजनमेव न स्यात्। समीचीनम्। अतः पाणिनेः वचनं तु किमपि व्यर्थं न भवति। अतः एतत् सूत्रं व्यर्थं न भवतु, तदर्थम् अत्र एवं सिद्धान्तः उच्यते अथवा प्रतिपाद्यते। सः कः सिद्धान्तः? तन्नाम अत्र अदसोमात् इति सूत्रारम्भसामर्थ्यात् अदसोसेर्दादुदोमः इत्यनेन कृते ऊत्वमत्वे सिद्धे एव भवतः, असिद्धे न भवतः। अस्मिन् पक्षे तत्र पूर्वत्रासिद्धम् इति न प्रवर्तते। ईदुदे द्विवचनम् इत्यस्य विषये प्रवर्ततां नाम, परन्तु अदसोमात् इति सूत्रारम्भः यः कृतः तत्सूत्रारम्भसामर्थ्यादेव अत्र असिद्धत्वं न प्रवर्तते। अन्यथा सूत्रं व्यर्थं स्यात्। सूत्रं व्यर्थं स्यात्, अपि च प्रगृह्यसंज्ञा अपि न स्यात्। अमो आसाते इत्यत्र प्रगृह्यसंज्ञायाः अभावे अनिष्टता चापि प्रसरेत्। अंवासाते इति अनिष्टः प्रयोगः सन्धियुक्तः स्यात्। अतः तदिदं सर्वं न भवेत्। तदर्थम् अत्र अयं सिद्धान्तः प्रतिपाद्यते यत् आरम्भसामर्थ्यादेव अत्र अदसोमात् इति सपादसप्ताध्याय्याः दृष्टौ अदसोसेर्दादुदोमः इति सूत्रं सिद्धमेव, असिद्धं न। अन्यथा सूत्रवैयर्थ्यम् अनिष्टप्राप्तिः च भविष्यति इति। सम्यक्। इदानीं व्याख्यानस्य पङ्क्तिम् अनुसरन्तु, भवतां तत्र स्पष्टता स्यात्। परन्तु व्याख्यानस्य पङ्क्तेः पठनात् पूर्वं व्याख्यानस्य या पङ्क्तिः मम हस्ते वर्तते, नाम मम हस्ते यत् प्रकाशनं वर्तते, तत्र मोतिलाल् बनारसिदास् प्रकाशनं यद् वर्तते, तत्र पङ्क्तौ कश्चन दोषः जातः वर्तते। सः दोषः अस्माभिः वारणीयः। पश्यन्तु, अहं पङ्क्तिं पठामि आदौ, समन्वयनं पश्चात् करोमि। कुत्र दोषः जातः, कः च परिष्कारः तत्र कर्तव्यः, तद् आदौ वदामि। किं कथयति? इतः पङ्क्तिं पश्यन्तु। यद्यप्ययमौकारो द्विवचनं भवति, तथापि पूर्वसूत्रेण प्रगृह्यत्वे कर्तव्ये
उत्वमत्वयोः असिद्धतया दकारात् औकारस्य एव दकारात् औकारस्य एव शास्त्रदृष्ट्या असत्वात्, तत्र मध्ये अवग्रहः स्थापितः अस्ति खलु, सः अवग्रहः नापेक्षितः। तद्भवन्तः अङ्कन्या गोलाकारं कुर्वन्तु अथवा अङ्कन्या तत्र तस्य वारणं कुर्वन्तु, तत् कट् कुर्वन्तु, सः अवग्रहः तत्र न अपेक्षितः। तत्र असत्वात् इति अर्थः नापेक्षितः, सत्वात् इत्येव अर्थः तत्र अपेक्षितः। तत्र किमर्थम् असत्वात् इति नापेक्षितम् इति पङ्क्तेः समन्वयनसमये वक्ष्यते मया। इतरत्र च यदि भवतां सविधे अन्या काचित् प्रतिः अथवा अन्यत् किमपि प्रकाशनं हस्ते वर्तते तर्हि तु चिन्ता एव नास्ति। तर्हि वयं यदि पाठः शुद्धः वर्तते तर्हि तु सः क्लेशः भवतां टीकायां नास्ति। गोपालदत्तपाण्डेयवर्येण सम्पादिते पाठे अयम् अवग्रहः नास्ति। अन्यत्रापि अहं द्वित्रान् पाठान् दृष्टवान्, तत्र अयम् अवग्रहः नास्ति। भवतु। इदानीं पङ्क्तेः समन्वयनं कुर्मः। मया उक्तः विषयः भवतां बुद्धौ अस्ति, स एव विषयः अत्र अस्ति, नूतनः विषयः कोऽपि नास्ति, परन्तु विशिष्टया शैल्या उक्तवान् अस्ति व्याख्याता तावदेव। किमुक्तवान्? यद्यपि अयम् ऊकारः द्विवचनं न भवति। कः ऊकारः? द्विवचनं भवति। कः ऊकारः? अमु इत्यत्र विद्यमानः ऊकारः। कथयति, तथापि पूर्वसूत्रेण प्रगृह्यत्वे कर्तव्ये, अर्थात् पूर्वसूत्रं किम्? ईदूदे द्विवचनं प्रगृह्यं, तेन सूत्रेण प्रगृह्यत्वे कर्तव्ये उत्वमत्वयोः असिद्धतया, नाम उत्वस्य मत्वस्य च असिद्धत्वं भवति तद्दृष्टौ सम्यक्। असिद्धतया दकारात् औकारस्य एव, एवं खलु, शास्त्रदृष्ट्या सत्वात्, नाम शास्त्रदृष्ट्या तत्र दकारात् परतः औकारः एव दृश्यते, ऊकारः न दृश्यते। अपि च दकारः एव दृश्यते, मकारः न दृश्यते। शास्त्रदृष्ट्या सत्वात् नाम औकारस्य एव तत्र सत्वं, सत्वं नाम विद्यमानत्वं वर्तते। यथा तस्य दृष्टौ उत्वमत्वे तु असिद्धे, उत्वं च मत्वं च उत्वमत्वे, उत्वमत्वे तु असिद्धे, अतः तत्र दकारात् परतः औकारः औकारमेव पश्यति। कः? ईदुदे द्विवचनम् इति सूत्रं सम्यक्। सत्वात् कथयति, पूर्वसूत्रेण तस्य प्रगृह्यत्वं न प्राप्तं। नाम ईदुदे द्विवचनम् इत्यस्य दृष्टौ तद् असिद्धम्, अतः प्रगृह्यत्वं न भवति। कथयति, इत्यनेन विधीयते। इत्यनेन नाम प्रगृह्यत्वं न प्राप्तम् इति अनेन विधीयते। अनेन नाम अदसोमात् इत्यनेन विधीयते इत्यर्थः। समीचीनम्। अग्रे कथयति, अदसोमात् इति सूत्रं प्रति तु सम्यक् उत्वमत्वे न असिद्धे। तर्हि सा एव शङ्का या भवद्भिः मम पुरतः उपस्थापिता आसीत्। का? भोः, अदसोमात् इत्यस्य दृष्टौ अपि असिद्धं स्यादेव खलु। अदसोसेर्दादुदोमः इति सूत्रं येन उत्वमत्वे क्रियेते, तदेव कथयति, अदसोमात् इति सूत्रं प्रति तु उत्वमत्वे न असिद्धे। कथयति, कुतः? आरम्भसामर्थ्यात्, नाम सूत्रारम्भसामर्थ्यात्, अन्यथा सूत्रमेव व्यर्थं स्यात्। तर्हि तादृशं सामर्थ्यं किं पूर्वसूत्रस्य नास्ति वा इत्यपि भवतां शङ्का स्यात्। तर्हि तादृशशङ्कायाः परिहारार्थं कथयति अग्रे व्याख्याता। किं? पूर्वसूत्रस्य तु तत्र न सामर्थ्यं, तस्य सामर्थ्यं नास्ति। तत्र असिद्धत्वस्य वारणाय यत् सामर्थ्यम् अपेक्षितं तत्सामर्थ्यम् अदसोमात् इत्यस्य एव वर्तते, पूर्वसूत्रस्य नास्ति। कुतः? कथयति, हरि एतौ विष्णु इमौ इत्यादौ चरितार्थत्वात्। नाम तस्य सूत्रस्य यदि अन्यत्र क्वापि प्रयोग एव न भवति स्म तर्हि अङ्गीक्रियते स्म यत् तेनैव सूत्रेण असिद्धत्वस्य वारणं क्रियते। परन्तु तत्सूत्रं तु अन्यत्र चरितार्थं वर्तते, नाम तस्य अन्यत्र प्रयोगः अस्ति,
उपयोगः अस्ति क्व हरि एतौ विष्णु इमौ यत्र उत्तमत्तयोः प्रसङ्गः नास्ति। सम्यक्। अतः पूर्वसूत्रस्य तु अत्र असिद्धत्ववारणाय सामर्थ्यं न भवति, अपि तु अस्य एव सूत्रस्य अदसोमात् इति सूत्रस्य आरम्भसामर्थ्यादेव तत्र असिद्धत्वं निवारितं भवति इत्यर्थः। समीचीनम् इति कश्चन विशेषः अत्र उक्तः व्याख्यात्रा। अधुना अग्रे या चर्चा क्रियते तस्याः चर्चायाः विषयः एवं भवति यत् किं स्त्रीलिङ्गे नपुंसकलिङ्गे अपि ऊकारान्तं यत् पदं दृश्यते अदस् शब्दस्य अमू इति, अमी इति तु न दृश्यते स्त्रीलिङ्गे अपि न च नपुंसकलिङ्गे, परन्तु अमू इति तु दृश्यते, नाम मकारात् परतः ऊ इति तु दृश्यते। सम्यक्। तर्हि किं तत् स्त्रीलिङ्गे विद्यमानम् अपि उदाहरणं यद् वर्तते अमू इति, तत् उदाहरणम् अस्य सूत्रस्य भवति वा न वा इति चर्चा इदानीं कर्तव्या वर्तते। कुतः? यतोहि मूले तत्र वयं पश्यन्तः स्मः विशेषेण पुल्लिङ्गस्य एव उदाहरणद्वयं प्रदत्तं। तत्र अमी ईशाः रामकृष्णौ अमू आसाते इति, अमू आसाते इति तत्र रामकृष्णौ इति विशेषणं दत्तम्। एतदेव स्फोरणाय नाम अत्र पुल्लिङ्गस्य एव उदाहरणं भवति, स्त्रीलिङ्गस्य नपुंसकलिङ्गस्य तु न भवति। समीचीनं। तर्हि अत्र एकः प्रश्नः अन्यः अपि उत्पन्नः भवति। किं? यदि स्त्रीलिङ्गस्य ऊकारान्तस्य अथवा नपुंसकलिङ्गे विद्यमानस्य ऊकारान्तस्य द्विवचनस्य उदाहरणम् अत्र अस्य सूत्रस्य न सम्भवति, तर्हि किं तेषां प्रगृह्यसंज्ञा एव न भवति वा इति जिज्ञासा जायते। एवं खलु? तर्हि तत्र उच्यते तेषामपि प्रगृह्यसंज्ञा भवत्येव, एवं किल? स्त्रीलिङ्गे प्रथमा विभक्तिः अस्ति, द्विवचने किं रूपम्? अमू। द्वितीया विभक्तिः अस्ति, तत्र द्विवचने किं रूपम्? अमू। एवं किल? एवमेव नपुंसकलिङ्गे अपि अमू इति रूपं भवत्येव खलु? तर्हि किं स्त्रीलिङ्गे विद्यमानः यः अमू इति शब्दः अथवा अमू इति पदम्, अथवा नपुंसकलिङ्गे विद्यमानं यद् अमू इति पदं, ततः परतः, तस्मात् परतः यदि अच् भवति तर्हि किं सन्धिकार्यं भवेत् वा इति जिज्ञासा जायते। नाम सन्धिकार्यं कदा भविष्यति? यदि प्रगृह्यत्वं तयोः न स्यात्, तदा सन्धिकार्यं भविष्यति। परन्तु इष्टं किम् अस्ति इति प्रश्नः आदौ भवति। इति चेत् स्त्रीलिङ्गे विद्यमानः यः अमू इति यत् अमू इति पदं दृश्यमानं वर्तते, नपुंसकलिङ्गे च विद्यमानं यद् अमू इति पदं दृश्यमानं वर्तते ऊदन्तं, तस्य अपि प्रगृह्यसंज्ञा अपेक्षिता अस्ति। तस्मादपि अचिपरतः प्रकृतिभावः एव अपेक्षितः अस्ति। परन्तु भेदः कः इति चेत् तस्य प्रगृह्यसंज्ञा
गतसूत्रेण एव सिद्धा भवति इति विशेषः। एवं खलु? अस्य सूत्रस्य प्रगृह्यसंज्ञार्थम् एतेन सूत्रेण प्रगृह्यसंज्ञार्थं स्त्रीलिङ्गस्य अमु अथवा नपुंसकलिङ्गस्यापि अमु इति उदाहरणम् अत्र स्वीकर्तव्यम् इति नास्ति। सम्यक्। यद्यपि कदाचित् प्रवृत्तिः अस्य सूत्रस्यापि स्यात्, परन्तु तयोः उभयोः अपि प्रगृह्यसंज्ञा गतसूत्रेण एव सिद्धा भवति। तर्हि इदानीं भवतां मनस्सु जिज्ञासा उत्पन्ना स्यात् इतोपि यत् गतसूत्रेण कथमत्र प्रगृह्यसंज्ञा? एवं खलु? भवता तत्र अमू अमी ईशाः अमू आसाते अमू इत्यत्र गतसूत्रेण न सिद्ध्यति, असिद्धत्वविचारः महान् उक्तः अस्माकं पुरतः आनीय। यदि अमू आसाते इति पुल्लिङ्गस्थस्य अमू इति ऊदन्तस्य अथवा ऊकारान्तस्य प्रगृह्यसंज्ञा गतसूत्रेण न सिद्ध्यति, एतेन सिद्ध्यति, अर्थात् अधसोमादित्यनेन सिद्ध्यति। तद्वत् स्त्रीलिङ्गे नपुंसकलिङ्गे विद्यमानस्यापि अमू इति ऊदन्तस्य अर्थात् ऊकारान्तस्य गतसूत्रेण प्रगृह्यसंज्ञा न स्यात्, असिद्धत्वात् अधसोमात् इत्यनेन एव उच्यताम् इति चेत् न, तथा न। कुतः न इति चेत् गतसूत्रेण स्त्रीलिङ्गे विद्यमानस्य अमू इत्यस्य नपुंसकलिङ्गे च विद्यमानस्य अमू इत्यस्य प्रगृह्यसंज्ञा सिद्ध्यति। समीचीनं। तत् कथं? तत् अस्माभिः तत्र स्त्रीलिङ्गे विद्यमानस्य अमू इति पदस्य नपुंसकलिङ्गे विद्यमानस्य च अमू इत्यस्य पदस्य रूपसिद्धिः ज्ञातव्या भविष्यति। तत्र का प्रक्रिया रूपसिद्धौ भवति तत् सूक्ष्मतया एकवारं विलिख्य द्रष्टव्यं भविष्यति। ततः परम् अयं विचारः अस्माकं स्पष्टः भविष्यति यत् गतसूत्रेण एव क्षन्तव्यः ईदुदेत् द्विवचनं प्रगृह्यम् इत्यनेन सूत्रेण एव तत्र नपुंसकलिङ्गे स्त्रीलिङ्गे च विद्यमानयोः अमू इत्यनयोः अथवा अमू इत्येतेषाम् अमू तत्र चत्वारि पदानि भवन्ति, प्रथमाद्विवचने द्वितीयाद्विवचने एवमेव नपुंसकलिङ्गे अपि गतसूत्रेण एव प्रगृह्यसंज्ञा सिद्ध्यति। यद्यपि एतस्यापि सूत्रस्य प्रवृत्तिः स्यात्, परन्तु गतेन एव सिद्धे। किमर्थम् एतत् सूत्रं प्रति स्त्रीलिङ्गस्य अथवा नपुंसकलिङ्गस्य उदाहरणं कर्तव्यं? सम्यक्। तत् कथं भवति? तदर्थम् इदानीम् अस्माभिः व्याख्यागतः तयोः शब्दयोः नाम स्त्रीलिङ्गे विद्यमानस्य अमू इत्यस्य यच्च प्रथमा द्वितीयायां च भवति, प्रथमायां द्वितीयायां च भवति, नपुंसकलिङ्गे विद्यमानस्य च अमू इत्यस्य यत् प्रथमा द्विवचने द्वितीया द्विवचने च भवति, तयोः सिद्धिः अस्ति ज्ञातव्या। तदर्थम् इदानीम् अग्रे व्याख्याता किं कथयन्नस्ति तदस्ति द्रष्टव्यम्। पश्यन्तु, स्त्रियौ फले वा स्त्रियौ पश्यन्तु, स्त्रियौ फले वा अमू आसाते नाम एकेन वाक्येन वाक्यद्वयं कथयन्नस्ति। नाम अत्र उदाहरणद्वयं भविष्यति। नाम स्त्रियौ अमू आसाते इति एकम् उदाहरणं, फले अमू आसाते, समीचीनम्। एवं रीत्या उदाहरणद्वयमत्र वर्तते। स्त्रियौ अमू आसाते
इति एकम् उदाहरणम्। अत्र अमू शब्दः कस्मिन् नाम स्त्रियौ अमू आसाते इत्यस्मिन् वाक्ये अमू इति कस्मिन् लिङ्गे इति चेत् स्त्रीलिङ्गे। कुतः? तस्य विशेषणं किं, तस्य विशेष्यं किं? स्त्रियौ, अतः तत् स्त्रीलिङ्गे। एवमेव फले अमू आसाते, सम्यक्। फलं फले फलानि, तर्हि फले अमू आसाते इत्यस्मिन् वाक्ये अमू इति कस्मिन् लिङ्गे इति चेत् नपुंसकलिङ्गे। कुतः? यतः तस्य विशेष्यपदं यद् वर्तते फले तन्नपुंसकलिङ्गे वर्तते, द्विवचने च वर्तते इत्यर्थः। समीचीनम्। फलशब्दः नपुंसकद्योतकः अपि वर्तते। नपुंसकशब्दस्य अर्थकथने अपि फलशब्दस्य उपयोगः क्रियते। लौकिकं फलं चेत् ग्राह्यं, तर्हि तत्फलं कथम् आस्ते, अथवा ते फले कथम् आसाते इत्यत्र का विवक्षा तद् द्रष्टव्यम्, अथवा धातोः अर्थान्तरं किमपि वाक्यस्य अर्थसङ्गत्यर्थम् आश्रयणीयं भवतु। नाम कथयति, स्त्रियौ फले वा अमू आसाते, अर्थात् स्त्रियौ अमू आसाते फले अमू आसाते इति स्त्रीलिङ्गे नपुंसकलिङ्गे च कथयति अग्रे। इति स्त्रीलिङ्गः नपुंसकलिङ्गश्च अदस् शब्दः, अर्थात् अदस् इति शब्दः न अत्र उदाहरणं, नाम अत्र उदाहरणं न भवति इति। समीचीनम्। अग्रे कथयति, तथा हि स्त्रीलिङ्गात् अदस् शब्दात्, इदानीम् उभयोः रूपसिद्धिः अस्माभिः सूक्ष्मतया द्रष्टव्या वर्तते। आदौ वयं स्त्रीलिङ्गे अमू इति शब्दं साधयामः, यच्च प्रथमा-द्विवचने द्वितीया-द्विवचने भवति। तदनन्तरं वयं नपुंसकलिङ्गे अमू इति शब्दम्, अमू इत्यस्य पदस्य सिद्धिं कुर्मः। शब्दस्तु अदस्, क्षन्तव्यः, शब्दस्तु अदस्, निष्पन्नं पदम् अमू इति। अस्तु, स्त्रीलिङ्गस्य आदौ प्रक्रियाम् अवधानेन बुद्धौ स्थापयामः। बुद्धौ यदि न तिष्ठति तर्हि टिप्पणीपुस्तिकायां लिखामः। अस्तु, किं कथयति, तथा हि स्त्रीलिङ्गात् अदस् शब्दात्, नाम स्त्रीलिङ्गे विद्यमानात् अदस् इति सकारान्तात् शब्दात् औङि, प्रथमाविभक्तेः द्विवचने औ इति प्रत्ययः भवति, द्वितीयाविभक्तेः द्विवचने औट् इति प्रत्ययः भवति, इत्यनयोः औङ् इति काचित् संज्ञा अस्ति, अग्रे ज्ञास्यते शब्दाधिकारे। नाम अनयोः औङ् इत्यपि नाम अस्ति इत्यर्थः। अतः एकत्र रूपसिद्धिः करिष्यते अस्माभिः। भवन्तः द्वितीया-द्विवचनस्यापि अत्र रूपसिद्धिम् अवगच्छन्तु। द्वितीयाविभक्तेः द्विवचनस्यापि रूपसिद्धिः प्रथमाविभक्तेः द्विवचनवदेव भविष्यति इति मम अभिप्रायः। अस्तु, का स्थितिः? अदस् औ इति। अग्रे कथयति, त्यदाद्यत्वे, नाम त्यदादिनामः इत्यनेन अदस् इत्यत्र यः सकारः तस्य सकारस्य अत्वं विधीयते। अतः अद अ औ इति स्थितिः। अग्रे कथयति, पररूपं लिखन्तः भवन्तु भवन्तः स्थितिम्, अथवा बुद्धिपुस्तिकायां, बुद्धेः पुस्तिकायां वा लिखन्तः भवन्तु। अस्तु, अग्रे इदानीं किमुक्तं, पररूपत्वे, नाम दकारोत्तरवर्ती यः अकारः, सकारस्य स्थाने च यः जातः अकारः, तयोः स्थाने पररूपत्वं भवति। किमायातम्? अद औ। सम्यक्। कथयति, अद इति अकारान्ततां भजते खलु, अतः स्त्रीत्वविवक्षायाम् अत्र टाप् प्राप्तः भवति, अतः टाप् भवति मध्ये। अतः का स्थितिः? अद आ औ, सम्यक्, सवर्णदीर्घः भवति। अदा औ इति आगतं खलु। अग्रे एकं सूत्रं कथयति, सवर्णदीर्घः कयोः मध्ये कृतः? अद टाप्, टापः सकाशात् लब्धः यः आ, टाप् प्रत्ययः स्त्रीत्वं वक्तुं भवति, अतः अत्र टाप् आगतः अस्ति। अतः अदा औ। समीचीनम्। स च टाप् अजाद्यतष्टाप् इत्यनेन भवति, तच्च सूत्रम् अस्माभिः स्त्रीप्रत्ययप्रकरणे पठिष्यते। सम्यक्।
अतः किं सम्पन्नम्? अदा औ अग्रे कथयति औं आपः इति शी भावः, अर्थात् औ स्थाने शी इति भवति। तस्य किम् अवशिष्यते? इ इति अवशिष्यते, शकारस्य इतसंज्ञा भवति। एवं खलु? का स्थितिः जायते? अदा इ, अदा इ इत्यवस्थायाम् अग्रे कथयति आदुगुणे, नाम आदुगुणे आदुगुणः इत्यनेन गुणः भवति, नाम अकारात् अचिपरे गुण एकादेशः भवति। अर्थात् अदा इत्यत्र यः आ इ इति च परतः वर्तते, अनयोः आ इ इत्यनयोः स्थाने ए इति गुणः भवति इत्यर्थः। समीचीनं। किं लब्धम्? अदे। तत्र कथयति अग्रे अदे इति स्थिते उत्वमत्वयोः अमू इति रूपम्। अदे इत्यस्यां स्थितौ उत्वमत्वयोः अमू इति रूपं सिद्ध्यति। केन? अदसोसेर्दादुधूमः इत्यनेन। तच्च त्रिपाद्यां भवति इति स्मर्तव्यं। सम्यक्। स्त्रीलिङ्गे विद्यमानस्य अमू इत्यस्य रूपसिद्धिः ज्ञाता। इदानीं नपुंसकलिङ्गे विद्यमानस्य रूपसिद्धिं जानीमः। कथयति अग्रे। आम्, एषा रूपसिद्धिः पुरतः भवतु, अचिरेण अत्र आगत्य पुनः चिन्तनं कर्तव्यमस्ति। विशिष्य अदे इत्यत्र अवधानं भवतु। सम्यक्। अग्रे कथयति तथा नपुंसकलिङ्गात् तस्मात् औङि, अर्थात् तस्मात् कस्मात्? अदस् इति शब्दात् औङि स एव प्रत्ययः आगच्छति। तत्रापि प्रत्ययस्तु सर्वत्र समानः भवति, औ इति। तदाद्यत्वे पूर्ववत् अत्वं कृतम्, अर्थात् अदस् इत्यस्य सकारस्य अ इति विहितः। अद अ औ पररूपत्वं द्वयोः अकारयोः अ इत्येव रूपं जायते। अतः किं भवति? अद औ इति जातं खलु, अद औ इति सम्पन्नम्। अग्रे कथयति नपुंसकाच्च इति एकं सूत्रम्। इति शी भावे एतेन सूत्रेण औ स्थाने शी इति कृतः। का स्थितिः जाता? अद शी, शी इत्यस्य इ अवशिष्यते, अद इ। सम्यक्। कथयति अग्रे आदुगुणे, नाम आदुगुणः नाम गुणः क्रियते, अदे इति भवति। सम्यक्। कथयति अग्रे उत्वमत्वयोः अमू इति रूपम्, अर्थात् अदसोसेर्दादुदोमः इत्यनेन दकारस्य मकारादेशः एकारस्य च स्थानेन्तरत्मः इति परिभाषाबलात् ऊ इति दीर्घः आदेशः। अतः अमू इति रूपं सिद्धं भवति प्रथमाविभक्तेः अथवा द्वितीयाविभक्तेः द्विवचने। समीचीनम्। अत्र कथयति इदानीं लिङ्गद्वयेपि अमू इत्यस्य रूपस्य रूपसिद्धिः भवतां पुरतः अस्ति। समीचीनम्। तत्र कथयति अत्र पूर्वसूत्रेण एव प्रगृह्यत्वं सिद्धम्। इदानीं मुख्यः विषयः अधुना चर्चयिष्यते। नाम पूर्वसूत्रं किम्? ईदूदे द्विवचनं प्रगृह्यम् इति कथयति। उत्वमत्वयोः असिद्धत्वे अपि, नाम अदसोसेर्दादुदोमः इति तन्मते असिद्धमेव अस्ति, सिद्धं नास्ति। असिद्धत्वेपि कथयति एकारस्य द्विवचनस्य सत्वात्। उत्तमत्वात् पूर्वं का स्थितिः आसीत्? अदे। उभयत्रापि अदे अदे इति स्थितिः लब्धा अस्ति, औङः शीभावं कृत्वा। एवं खलु? अदा इ इति स्त्रीलिङ्गे तदनन्तरं गुणः कृतः आसीत् अदे। नपुंसकलिङ्गे अद इ गुणः कृतः अदे इति लब्धं। तदनन्तरं खलु उत्तमत्वं विहितं। तत्र एकारः यः वर्तते सः एकारः परादिवद्भावेन अन्तादिवच्च इति पूर्वं पठितं खलु, द्विवचनत्वं भजते। समीचीनम्। अतः द्विवचनत्वम् अस्य एकारस्य वर्तते। नाम भवतु नाम ईदूदे द्विवचनं प्रगृह्यम् एतस्य दृष्टौ तत्र
अदुसो सेर्दादुदोमः इत्यनेन विहितयोः उत्वमत्वयोः असिद्धत्वं, परन्तु एत्वं यद्विहितं नाम एकारः कुतः लब्धः? गुण एकादेशेन खलु लब्धः। सः तु सिद्धः एव कुतः? सपादसप्ताध्याय्यामेव सत्त्वात्। गुणविधानं तु त्रिपाद्यां नास्ति, अतः एकारः लभ्यते। अयञ्च एकारः परादिवद्भावेन द्विवचनत्वं भजते। अतः ईदुदेदन्तम् ईत् ऊत् एदन्तम् एदन्तत्वम् अत्र पश्यति नपुंसकलिङ्गे स्त्रीलिङ्गे च किम्? ईदुदे द्विवचनमिति सूत्रम्। अतः तेनैव अत्र प्रगृह्य संज्ञा सिद्धा भवति। आम्, दकारस्य मकारादेशः ऊत्वञ्च तत्तु अस्माभिः दृश्यते वा न वा? येषां मते सर्वं सिद्धम् अस्ति, सपादसप्ताध्यायी अपि त्रिपादी अपि। परन्तु तन्मते तु तत्र अदे एतावत्पर्यन्तमेव दृश्यते। तस्य कृते एकारः अपेक्षितः, तस्य द्विवचनत्वम् अपेक्षितं, तत्सर्वं सः प्राप्नोति। अतः तत्समये तस्य प्रगृह्य संज्ञां करोति। ततः परतः अच् यदि स्यात् तर्हि प्लुतप्रगृह्य अचिनित्यम् इत्यनेन तत्र प्रकृतिभावोऽपि भवति इति। समीचीनम् इति एतावता विवरणेन ज्ञायते यत् नपुंसकलिङ्गे अमु, स्त्रीलिङ्गे च अमु इति उदाहरणं अनयोः अपि प्रगृह्यसंज्ञा भवति, परन्तु सा प्रगृह्यसंज्ञा तु ईदुदे द्विवचनं प्रगृह्यम् इत्यनेन एव सिद्धा भवति इत्यर्थः। सम्यक्। अपि च तादृशी स्थितिः पुल्लिङ्गे न लभ्यते। एवं खलु? तत्र पश्यन्तु, अद औ इत्यवस्थायां वृद्धिरेकादेशः कृतः आसीत्, तस्यापि रूपसिद्धिः भवतां पुरतः एव अस्ति। अदौ तत्र औ लभ्यते। औ च ईदुदेत्सु नान्तर्भूतः भवति। अतः प्राक्तनसूत्रेण तत्र प्रगृह्यसंज्ञा वक्तुं नैव शक्यते। समीचीनम्। अतः पुल्लिङ्गस्थाने तदेव कथयति अग्रे व्याख्याता। अतः पुल्लिङ्गे एव अदस् शब्दः अर्थात् अदस् शब्दः अत्र उदाहरणम्। अत्र नाम कुत्र? अदसोमात् इति सूत्रे उदाहरणम् इति प्रदर्शयितुं रामकृष्णौ इत्युक्तम्। अर्थात् रामकृष्णौ इति तत्र विशेषणं प्रदत्तम्। समीचीनम्। कुत्र? उदाहरणे अमी ईशा। अमी इति तु श्रुत्वैव ज्ञायते पुल्लिङ्गे, अतः स्त्रीलिङ्गे वा नपुंसकलिङ्गे कदापि अमी इति रूपं न भवत्येव। उत्तमम्। इति अस्ति कश्चन विशेषः अत्र। यद्यपि मूले साक्षात् एते विषयाः नोक्ताः, परन्तु मूले ग्रन्थकारेण स्वीयेन व्यवहारेण एते विषयाः ज्ञापिताः सन्ति। अमी ईशाः, तत्र ईशाः इति पुल्लिङ्गस्थं विशेषणं स्वीकृत्य अमी इति च पुल्लिङ्गे एव भवति इत्येकम्। अमू आसाते इति एव न पठितवान् सः, तत्र विशेषणं दत्तवान्। किं? रामकृष्णौ अमू आसाते। तेन तत्र तत्र पठितुः यः तत्र अवधानेन बुद्धिं कृत्वा तत्र पठन् भवति, तस्य मनसि तत्रैव प्रश्नः उत्पन्नः भवति, भोः कुतः पुल्लिङ्गस्थानि एव उदाहरणानि, कुतः स्त्रीलिङ्गस्य अथवा नपुंसकलिङ्गस्य उदाहरणानि अत्र नोपात्तानि, न प्रदत्तानि? तस्य च समाधानम् एवं विद्वद्भिः अग्रे व्याख्यानेन क्रियते। तदिदं सर्वं महाभाष्यादिभिः सङ्कलय्य एव व्याख्यातारः अथवा ग्रन्थकाराः अग्रे अग्रे भवन्ति लिखन्तः।
मित्राणि, अस्मिन् पाठे तावत् एतावदेव भवतु। अग्रिमपाठे वयम् अत्र मात् इति पदग्रहणस्य किं प्रयोजनमिति द्रक्ष्यामः। विशिष्टाः विचाराः अग्रे इतोपि सन्ति अस्मिन् सूत्रे। ततः प्रकृतिभावप्रकरणस्य एव अन्येपि विचाराः अस्माभिः अत्र क्रमशः करिष्यन्ते। नूनं वयम् अग्रे स्वाध्यायक्रमे अनवरततां करिष्यामः एव, तत्र भवन्तः विश्वसन्तु। अपि च अत्रैव अस्य पाठस्य उपसंहरणं क्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अच्सन्धिप्रकरणस्य अस्य द्वाषष्टितमः अथवा द्विषष्टितमः अथवा द्वाषष्टः अथवा द्विषष्टः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।